एल्गु नमस्कार उद्योगकागी अथवा उद्योगवृद्धिकार्थनास्तोत्र का देवं कारुण्यसम्पूर्णं विज्ञानाहारिणप्रभुं साफल्यदं समाराध्यां नमामि सदयं सदा मार्गं निर्मलमिच्छामि विघ्नेशरहितं शुभं सन्देहभयविघ्नेषु साहाय्यं त्वं कुरुष्व मे <mechanical military> अन्तर्गते बाह्यगते कार्ये विघ्नहरो मम त्वदयाश्रयात्तदैव स्यात्युद्योगे स्थानवर्धनं ज्ञानं निर्णयसिद्ध्यर्थं मार्गदर्शनमेव मे सर्वेश्च कृतकार्येषु सामर्थ्यं मे प्रदेहि भो शक्तिसाहसमैश्वर्यं धैर्यं साहाय्यमेव च सर्जनेऽपि माश्रिताय प्रदेहि मे सर्वे जनास्सहकारः सकारात्मकदायिनः वेष्टिताः सन्तु मे नित्यं मार्गेऽपि तत्कृपान्विते क्षमातायां वरां देवा शिष्यमेवानुशासकं शिक्षाक्षेत्रोचितपदं त्वयि भक्तं च देहि मे उद्योगसिद्धये नित्यं त्वं नमाम्यहं कृपया ते सफला त्वं प्राप्तुमिच्छामि सत्वरं लभेयमार्थिकस्थैर्यं सुखरक्षां यशः सदा पारिवारिकसन्तोषं कर्माण्यानन्दमाप्नुयां विश्वासभक्तिसंयुक्तस्तै नित्यमहं विभो मार्गं दर्शय नित्या ಉದ್ಯೋಗೇ ಸದೃಶಪ್ರದ ಓಂ ಶಾಂತಿ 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 ಉದ್ಯೋಗ ಪ್ರಾರ್ಥನಾ ಸ್ತೋತ್ರ ಸಂಪೂರ್ಣ ಈ ಶ್ಲೋಕ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದ ಪಕ್ಷದಲ್ಲಿ ನೀವು ಈ ಶ್ಲೋಕ್ ಶ್ಲೋಕಕ್ಕೆ ಒಂದು ಲೈಕನ್ನು ಕೊಡಿ ಹಾಗೂ ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ಎಲ್ಲರಿಗೂ ಧನ್ಯವಾದಗಳು